कृतभिहितो भावो द्रव्यवत् प्रकाशते इति भाष्यविरोधात् इत्यत आह। आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथाशास्त्रे स खञादिष्वपि क्रमः। भूषणसारकारिका भवति। असत्त्वभूतक्रिया धातुवाच्या पूर्वमुक्तं साध्यावस्थापन्ना क्रिया एव धात्वर्थः। धात्वर्थव्यापारः कः? सः साध्यत्वेन अभिधीयमाना क्रिया इत्युक्तं। तर्हि असत्त्वभूता इत्यपि तत्र प्रतिपादितं पूर्वमेव। तादृशक्रियायाः एव धात्वर्थत्वे पाकः इत्यत्रापि तत्प्रत्यापत्तिः तज्ज्ञानं स्यात्। अर्थात् पाकः इत्यत्रापि पच् धातुः अस्ति, घञ् प्रत्ययः अपि अस्ति। भावार्थे घञ् प्रत्यये विधानं, परन्तु धातोः अर्थः पच् इत्यस्य अर्थः भावना अथवा व्यापारः। कीदृशव्यापारः? साध्यः व्यापारः। एवं पाकः इत्यत्र पच् धातुः अस्ति इति कारणेन साध्यक्रियायाः प्रतीतिः भवति। एवं प्रतीतिः इष्टा इति कथयितुं न शक्यते इति पूर्वपक्षेण उच्यते। न च इष्टावत्तिः। किं कारणं? कृतभिहितो भावो द्रव्यवत् प्रकाशते इति भाष्यविरोधात्। महाभाष्यकारस्य वचनमस्ति कृतभिहितः भावः द्रव्यवत् प्रकाशते। कृत् नाम कृदन्तं, प्रत्ययग्रहणे तदन्ताग्राह्याः। कृतभिहितः कृदन्तेन अभिहितः भावः द्रव्यवत् प्रकाशते। द्रव्यवत् प्रकाशे नाम सत्त्वभूतम् इव प्रकाशते, सत्त्वभूतम्। एवं भाष्यकारेण एवम् उक्तम्। अतः तत्र द्रव्यवदेव खनन्द पाकशब्दस्य अर्थः व्यापारः। तर्हि किं समाधानं भवति? अस्माकं वैयाकरणानां समाधानं भूषणसारकारिकया उच्यते। आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे स खञादिष्वपि क्रमः। आख्यातशब्दे यथा शास्त्रे आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता तथा एव खञादिष्वपि क्रमः। अत्र आख्यातशब्दे इत्युक्ते पचति इति आख्याते भागद्वयं प्रकल्प्य, भागद्वयमस्ति, तत्र इति आशयः नास्ति इति भूषणसारकारः वदति। आख्यातशब्दे नाम पश्यमृगो धावति इत्यादौ। पश्यमृगो धावति इति एकं वाक्यम् इति पूर्वं प्रतिपादितं। तत्र तिङन्तद्वयम् अस्ति। धावति पश्य। एवञ्च तिङन्तद्वयसत्त्वेपि एकं वाक्यं, भाष्यकारमतेन एकं वाक्यमेव भवति। एकवाक्यत्वमपि अस्माभिः साधितं तत्र। तत्र भागाभ्याम् इत्युक्ते आख्यातशब्दे इत्यस्य आख्यातघटितवाक्ये भागाभ्याम् इत्यस्य तिङन्ताभ्याम् इत्यर्थः व्याख्यायते भूषणसारकारेण। प्रकृतिप्रत्ययभागाभ्याम् इति विवरणकारेण उक्तं तद् असाधु इति
भूषणसारकारस्य कौण्डभट्टस्य अभिप्रायः। यतः पचति इत्यत्र आख्यातेपि भागद्वयमस्ति। तत्र भागद्वयं प्रकृतिप्रत्ययरूपं। तद्विषयेन तत्र तिङन्तद्वयम् यत्र अस्ति तत्र भागाभ्याम् एकेन तिङन्तेन साध्यरूपता उच्यते, अपरेण तिङन्तेन साधनरूपता उच्यते। तत्र यथाक्रमं तत्र ग्रहणं भवति। यतः पश्य इत्यत्र पश्यमृगो धावति इत्यत्र पश्य इत्यत्र दृशुधातुः अस्ति। दृशुधातोः वाच्यः व्यापारः साध्यः। पुनः धावति इत्यत्र तिङन्तार्थः कर्ता अस्ति। तादृशकर्तृनिष्ठव्यापारः धावनं भवति। तद् धावनं साधनत्वेन कर्मत्वेन अन्वेति। पश्यति इत्यत्र पश्य इत्यत्र दृशधातोः अर्थः अस्ति। दृशधातोः अर्थः दर्शनव्यापारः अस्ति। एवञ्च दर्शनव्यापारस्य कर्मतया धावति इति धावनक्रियायाः अन्वयः। तत्र धावनक्रिया अन्वेति कर्मत्वेन। एवञ्च साधनरूपता अपि तिङन्तान्तर्गत धातोः अर्थस्य व्यापारस्य अस्ति इति। साध्यत्वं क्रियान्तराकाङ्क्षा अनुत्थापकता अवच्छेदकरूपवत्वं पूर्वमेव उक्तं। क्रियान्तरायाः आकाङ्क्षाम् उत्थापयति तर्हि साध्यं नास्ति। क्रियान्तराकाङ्क्षायाः अनुत्थापकत्वम् अस्ति तर्हि साध्यं भवति। पचति इत्यादि श्रवणे अन्यस्याः क्रियायाः आकाङ्क्षा श्रोतुः न भवति। परन्तु पाकः इति श्रुते क्रियान्तरस्य आकाङ्क्षा भवति। तत्र पाकः इति पदं क्रियान्तराकाङ्क्षाम् उत्थापयति। अतः तत्र क्रिया साध्या न, तत्र सिद्धभावः अस्ति। पचति इत्यत्र क्रियान्तरस्य आकाङ्क्षा न भवति। पचति इति प्रयोगे अस्माकं क्रियान्तराकाङ्क्षा न भवति। एवञ्च क्रियान्तराकाङ्क्षायाः अनुत्थापकत्वात् पचति इत्यत्र क्रिया साध्या। किं नाम साधनत्वम् इत्युक्ते साधनत्वं कारकत्वेन अन्वयित्वं। कारकत्वेन अन्वयित्वम् एवञ्च कर्मत्वेन अत्र कर्मत्वेन वा करणत्वेन वा क्वचित् कर्तृत्वेन वा अन्वयः भवति। उदाहरणं कृदन्तस्य तर्हि तत्र सिद्धत्वमस्ति, तद् साधनं भवति। एवञ्च कारकमित्युक्ते क्रियान्वयी कारकम्।
क्रियान्वयी क्रियान्वयी कारकं भवति एवञ्च साधनं भवति. कथं क्रियान्वयी भवति इत्युक्ते क्रियायाः साधनं भवति. क्रियां साधयति. क्रियां साधयति इत्युक्ते क्रियायाः निष्पत्तौ व्यापारः भवति. एवञ्च एकैकस्य कारकस्य तत्र क्रियायाः साधनत्वमस्ति. क्रियां साधयति एकैकं कारकं. यथा चैत्रः ओदनं पचति. चैत्रः ओदनं पचति स्थाल्यां. चैत्रः ओदनं भवति स्थाल्याम् अग्निना. एतादृशस्थलेषु एकैकस्यापि कारकस्यापि क्रियाजनकत्वमस्ति. तत्र क्रियाजनकेषु कारकेषु मध्ये स्वतन्त्रतया इतरकारकाणां प्रेरणारूपेण वर्तने स्वातन्त्र्यं यस्य अस्ति इति वक्तुः विवक्षा अस्ति. तद् कारकं कर्तृकारकम्. एवं विवक्षातः कारकं भवति. एवं साधनरूपेण क्रियायाम् अन्वेति. क्रियाजनकत्वम् इति वयं वदामः. क्रियानिर्वर्तकत्वं कारकत्वं. येन केन प्रकारेण क्रियायाम् अन्वयित्वं न, क्रियायाः निष्पादने भागभाक् भवति कारकम्. तत्र सखनादिष्वपि क्रमः. इदानीं पश्य मृगो धावति. मृगः धावति. मृगैककर्तृकः उत्कटगमनरूपः व्यापारः अस्ति. मृगः धावति. पश्य एवञ्च कर्मत्वेन तादृश उत्कटधावनम् अन्वेति. पश्यमृगो धावति इति यस्मिन् अवसरे कश्चित् वदति तर्हि मृगकर्तृकं धावनम् एव द्रष्टव्यं. तत्रैव तात्पर्यं वक्तुः. मृगदर्शनेन मृगस्य धावनविशेषस्य दर्शने धावनं द्रष्टुं न शक्यते, क्रिया द्रष्टुं न शक्यते. क्रिया भिण्डीभूता निदर्शयितुं न शक्यते. परन्तु क्रिया यत्र अस्ति तद्दर्शनेन क्रिया दृष्टिविषयः भवति. तद्वारा एवञ्च तादृशधावनमेव अत्र कर्मत्वेन अन्वेति. एवं मृगैककर्तृकं यद् उत्कटधावनं तत्कर्मकं त्वदैककर्तृकं प्रेरणाविषयीभूतं दर्शनं. पश्यमृगो धावति इत्यत्र एवं शब्दबोधः. पश्य इति लोट् भवति इति कारणेन प्रेरणाविषयीभूतं दर्शनमिति वयं वदामः. एवञ्च त्वत्कर्तृकं प्रेरणाविषयीभूतं दर्शनं तद्दर्शनस्यैव तत्र मुख्यविशेषत्वं. तत्र
या क्रिया अस्ति, यः व्यापारः अस्ति, तस्य व्यापारस्य साध्यत्वेन प्रतीतिः। मृगो धावति इत्यत्र धावनक्रिया अस्ति, धावनक्रियायाः पश्येत्यत्र विद्यमान दर्शनक्रियायां कर्मत्वेन साधनत्वेन अन्वयः। खनादिषु अपि एवं क्रमः अस्ति। यथा पश्यमृगो धावति इत्यत्र एकत्र विद्यमानस्य व्यापारस्य अपरत्र विद्यमाने व्यापारे साधनत्वेन अन्वयः। एका क्रिया साध्या, अपरा क्रिया साधनं। तद्वत् खननस्थलेपि खनन्तेपि प्रकृत्या साध्यावस्था, प्रत्ययेन साधनावस्था। अत्र पचुधातुः प्रकृतिः। पाकः इति फलम् अर्थः। पाक निष्पादकव्यापारः, पाकजनकव्यापारः अस्ति। सः व्यापारः अपि पचुधातोः अर्थः। सः व्यापारः साध्यः पुनः प्रत्ययेन घञ्युप्रत्ययस्य भावे विहितस्य घञ्युप्रत्ययस्य तत्र साधनावस्था अस्ति। एवञ्च कृदभिहितः भावः द्रव्यवत् प्रकाशते। कृत्प्रत्ययेन अभिहितः भावः द्रव्यवत् प्रकाशते। द्रव्यस्य विशेषः कः? द्रव्ये लिङ्गसङ्ख्यान्वयित्वम् अस्ति। पाकः पुंलिङ्गस्य अन्वयः, संख्या एकत्वसंख्यायाः अन्वयः। पुनः तस्यैव अन्यत्र साधनत्वेन अन्वयः भवति। पाकं करोति कर्मत्वेन अन्वयः। पाकेन अन्नं साध्यते, पाकेन इति इत्यत्र करणसाधनत्वेन अन्वयः। एवं विविधसाधनत्वेन अपि अन्वयः भवति। एवञ्च प्रत्ययार्थस्य खनर्थस्य व्यापारस्य लिङ्गान्वयत्वं भवति। लिङ्गान्वयः तत्र अस्ति, संख्यान्वयः तत्र अस्ति, साधनत्वान्वयः अपि भवति। एवञ्च पाकः इत्यत्र भागद्वयमस्ति। एकः धातुः, अपरः कृत्प्रत्ययः। तत्र प्रकृत्या अर्थात् धातुना साध्यावस्थापन्ना क्रिया उच्यते, प्रत्ययेन साधनावस्थापन्ना क्रिया उच्यते। एवं तर्हि भेदः कः? पचति इत्यत्रापि धातुना साध्या क्रिया उच्यते। पाकः इत्यत्रापि धातुना साध्या क्रिया उच्यते। एवं तर्हि तत्र भेदः कः? कृदन्तस्य तिङन्तस्य च विषये
क्रियायाः भेदः कः? इयान् परं विशेषः घनाद्युपस्थाप्य लिङ्गसङ्ख्यान्वयिनी कारकान्वयिनी च। घनाद्युपस्थाप्य भावना। उपस्थाप्य नाम घनादिबोध्य घनादिवाच्य भावना क्रिया लिङ्गसङ्ख्यान्वयिनी कारकान्वयिनी च। एवं तत्र अहं पूर्वमेव उक्तवान्, संख्यान्वयति पाकः एकत्वसंख्यान्वयति, पाकः पाकाः पाकौ द्वित्वसंख्या पाकौ इत्यत्र, पाकाः इत्यत्र बहुत्वसंख्या, पाकं इत्यत्र कर्मत्वं, पुनः पाकः इत्यत्र पुंस्त्वम्, एवञ्च संख्यान्वयति लिङ्गमन्वयति कारकत्वमपि अन्वयति। एवञ्च लिङ्गसङ्ख्यान्वयिनी कारकान्वयिनी च घनादिकृत्प्रत्यान्तोपस्थाप्य भावना। आख्यातान्तोपात्ता तु नैवम्। आख्यातान्त तिङन्त उपस्थाप्य, तिङन्ते यो धातुः तेन उपस्थाप्य नैवम्। अर्थात् तत्र संख्या अन्वयः नास्ति क्रियायां, लिङ्गान्वयत्वं नास्ति, कारकत्वम् अन्वयति वा न वा? पूर्वं किमुक्तं? पश्यमृगो धावति इत्यत्र धावति इति तिङन्ते यः धातुः अस्ति तदर्थः उत्कटगमनं पश्य इत्यत्र विद्यमान धातोः अर्थभूतव्यापारे कारकत्वेन अन्वयति इति। एवम् आख्यातान्तोपात्ता तु नैवमित्युक्ते लिङ्गान्वयिनी न भवति, संख्यान्वयिनी न भवति, परन्तु क्वचित् कारकत्वेन अन्वयित्वं तस्याः। एवं दृष्टान्तद्राष्टान्तिकता अन्तिकता एवमेव भवति। तत्र भागद्वयेन तत्र साध्यसाधनरूपता उच्यते। एवम् उभयोः समानत्वं नास्ति, एक एव भेदः। कृतन्तोपस्थाप्य भावना कारकत्वेन अन्वयिनी भवति, लिङ्गसङ्ख्यान्वयिनी च भवति, परन्तु तिङन्तोपस्थाप्य भावना लिङ्गान्वयिनी न भवति, संख्यान्वयिनी च न भवति, परन्तु कारकत्वेन अन्वयति भवति। इदानीं तत्र पूर्वपक्षः आगच्छति, न च घनन्ते धातुना तथाभिधाने मानाभावः। घनन्ते धातुना साध्यावस्थापन्ना क्रिया अभिधीयते इत्यत्र किं प्रमाणं? प्रमाणं नास्ति इति पूर्वपक्षः। अस्माभिः निरस्यते ओदनस्य पाकः इति कर्मषष्ट्याः मानत्वात्। ओदनस्य पाकः इति ओदनस्य पाकः, ओदनस्य इति षष्ठी भवति।
कर्तृकर्मणोः कृति कृतयोगे कर्तरि कर्मणि च षष्ठी भवति. अत्र ओदनः कर्म इत्यतः कर्मणि षष्ठी एवञ्च ओदनकर्मकः पाकः पाकव्यापारः. तत्र कर्मषष्ठी अस्ति. कुत्र कर्मणः अन्वयः? कर्मणः अन्वयः साध्यावस्थापन्नायां क्रियायां. पाकः इत्यत्र धातुना पाक साध्यावस्थापन्ना क्रिया उच्यते इत्यतः तत्र अन्वयः भवति. एवञ्च कर्मषष्ठीविधानं तादृशप्रयोगश्च तत्र मानं भवति, प्रमाणं भवति. तदानीं तत्र वाच्यः भवति वा व्यापारः साध्यावस्थापन्नः इति सन्देहः अस्ति. अत्याहृत्य वक्तुं शक्यते वा न वा इति. न च अत्याहृततिङन्तक्रियान्वयात् षष्ठी. न च वाच्यम् अध्याहृततिङन्तक्रियान्वयात् षष्ठी इति न च वाच्यम्. कर्तृकर्मणोः कृति इति कृदन्तेन योग एव तद्विधानात्. कर्तृकर्मणोः कृति इति कृदन्तेन योगे एव षष्ट्याः विधानं. न तु तिङन्तक्रियां कामपि अत्याहृत्य तत्र अन्वयः भवति अतः षष्ठी इति वक्तव्यं. षष्ठी कृदन्तयोगे एव तत्र कर्मणः षष्ठीविधानं. कर्तृषष्ठीविधानं कर्तृकर्मणोः कृति इति. पुनः न लोकाव्यनिष्ठा खलर्तॄणाम् इति ल्यादेशयोगे षष्ठी निषेधाच्च. यदि तिङन्तम् अत्याहृत्य तत्र अन्वयः इति कथयितुं यत्नः भवति वा उचितः वा नैव. किं कारणं? ल्यादेशयोगे न लोकाव्यनिष्ठा खलर्तॄणाम् इत्यत्र ल इत्यत्र ल्यादेशः. ल्यादेशयोगे षष्ठी न भवति इति सूत्रात् लिभ्यते. एवञ्च षष्ठीनिषेधात्. तत्र षष्ठीनिषेधात् अत्याहृतक्रियामादाय अत्याहृततिङन्तमादाय तत्रत्य साध्यक्रियायाम् अन्यः इति न वक्तव्यम्. अतः ओदनस्य पाकः इति कर्मषष्ठीविधानं तत्र प्रमाणमेव भवति. पाक इत्यादिषु कृदन्तेषु धातुना साध्याक्रिया अभिधीयते इत्यत्र. एवं रीत्या काष्ठैः पचति इत्यादि अपि इष्टमेव. एवं रीत्या काष्ठैः पचति. तत्र काष्ठैः इति करणतृतीया. करणतृतीयाः कुत्र अन्वयः? तत्र धात्वर्थपरिधातु अन्वयः. तद्वत् काष्ठैः पाकः अपि प्रयोगः इष्टः. काष्ठैः पाकः. काष्ठैः पचति इत्यत्र यथा काष्ठैः इति कर्मणः अन्वयः साध्यावस्थापन्नायां क्रियायां भवति, तथा पाकः इति खञ्जन्तस्थले धातुवाच्यायां साध्यावस्थापन्नायां क्रियायां काष्ठैः इति करणस्यापि अन्वयः
अतः कारणतृतीय अपि तत्र भवति काष्ठैः पाकः। एवं फलांशोऽपि धातुना असत्वावस्थापन्न एव उच्यते। असत्वावस्थापन्नः इत्युक्ते धातुना अपि उच्यमानः फलांशः अपि सत्यः न तु सिद्धः। किं कारणम्? अत एव स्तोकं पचतीतिवत् स्तोकं पाकः इत्युपपद्यते। स्तोकं पचति, स्तोकं पचति इत्यत्र तिङन्ते यः धातुः तस्य अर्थः यत् फलं तत् फलमपि साध्यं भवति। तत्र सन्देहः नास्ति। साध्यमिति कारणेन व्यापारः अपेक्षितः, तेन व्यापारेण फलं साध्यते। पाकः इत्यत्र पचधातोः अर्थः अस्ति। तत्र फलं पचधातोः अर्थभूतं यत् फलमस्ति तत् फलमपि साध्यं भवति। असत्वावस्थापन्नः एव। सत्वावस्थापन्नः इति तर्हि द्रव्यवत् भवति। असत्वावस्थापन्नः नाम साध्यः, साध्यः भवति। अतः स्तोकं पचति इत्यत्र स्तोकमिति द्वितीया कथं? स्तोकशब्दस्य अल्पमित्यर्थः। स्तोकं पचति इत्यत्र स्तोकस्य कुत्र अन्वयः? स्तोकशब्दस्य फले अन्वयः। एवञ्च पाकव्यापारेण यत् फलं निष्पद्यते तद्फलं स्तोकम् अल्पं भवति। एवञ्च तत्र कथं द्वितीया भवति फले अन्वेति इति कृत्वा फलस्य कर्मत्वेन व्यापारे अन्वयात्। तत्र कर्मणि द्वितीया भवति इति कारणेन स्तोकम् इत्यत्र द्वितीया। वस्तुतः क्रियाविशेषणानां कर्मत्वमपि अस्ति। क्लीबत नंसकलिङ्गम् अपि भवति। पञ्च स्तोकं पचति इति प्रयोगः इष्टः। तद्वदेव स्तोकं पाकः इत्यपि उपपद्यते। स्तोकं पाकः क्रियाविशेषणत्वेन यद्यपि भवति तत्र विशेषणं कुत्र अन्वेति? विशेषणं पचु धात्वर्थ फले अन्वेति तर्हि स्तोकं पाकः एवञ्च साध्यावस्थापन्न फले अन्वेति तर्हि स्तोकं पाकः इति प्रयोगः। पुनः खञर्थे व्यापारे, खञर्थे सिद्धावस्थापन्ने व्यापारे अन्वये तर्हि तत्र स्तोकः पाकः इति प्रयोगः। स्तोकं पाकः इति प्रयोगः अस्ति फले अन्वयः स्तोकस्य। अतः तत्र अन्वयात् कर्मत्वं भवति। अतः द्वितीय। स्तोकः पाकः इत्यत्र तत्र स्तोकशब्दस्य व्यापारे अन्वयः। साध्यावस्थापन्नः व्यापारः नास्ति। सिद्धावस्थापन्नः खञ् प्रत्ययवाच्यः व्यापारः।
तत्र अन्वयात् तत्र यथा पुंस्त्वम् एकत्वञ्च पाकः इत्यत्र तद्वदेव विशेषणस्य स्तोकस्यापि पुंस्त्वम् एकत्वञ्च स्तोकः पाकः इति प्रयोगः. एवम् इदानीम् उक्तस्य स्पष्टता भवतु इति कृत्वा पुनरपि भूषणसारे उच्यते एतदेव स्पष्टयति साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना सिद्धभावस्तु यस्तस्याः स घनादिनिबन्धनः. साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना. तत्र खनादिस्थले धातुरूपनिबन्धना धातुरूपं निबन्धनं यस्याः सा एवञ्च धातुरूपेण प्रतिपादिता साध्यत्वेन क्रिया एवञ्च धातुरूपवाच्या भवति साध्यत्वेन प्रतीयमाना क्रिया तत्र घनन्ते. सिद्धभावस्तु यस्तस्याः स घनादिनिबन्धनः. खनादिप्रत्ययनिबन्धनः भवति. खनादिप्रत्ययबोध्यः वाच्यः भवति. सिद्धभावः क्रियायाः सिद्धभावः पाकः इत्यत्र न च घनादिभिः सिद्धत्वेन अभिधाने मानाभावः. पूर्वपक्षः स्यात् किं प्रमाणं? प्रमाणं नास्ति. न च वाच्यं घनादिभिः सिद्धत्वेन अभिधाने मानाभावः इति वयं वदामः. एवं न वक्तव्यं. मानमस्ति, प्रमाणमस्ति. कः तत्र प्रमाणत्वेन विद्यते? पाक इत्युक्ते भवति नष्टो वेति आकाङ्क्षा उत्थापनस्यैव मानत्वात्. पाकः इति वयं वदामः तर्हि तदानीं क्रियान्तराकाङ्क्षा उत्तिष्ठति. क्रियान्तराकाङ्क्षा इदानीं पाकः इत्युक्ते पाकः किं भवति? तत्र पाकः अभवद्वा भवति वा भविष्यति वा इति आकाङ्क्षा, क्रियान्तरस्य आकाङ्क्षा. एवञ्च पाकः जातः वा पाकः नष्टः वा एवञ्च भवति नष्टः इत्यादि आकाङ्क्षा भवति. पाकः इत्युक्ते क्रियान्तरस्य नाशस्य वा क्रियान्तरस्य सत्ताव्यापारस्य वा सत्तानुकूलव्यापारस्य वा आकाङ्क्षा भवति. तादृश आकाङ्क्षायाः उत्थानमेव तत्र प्रमाणं. पाकः इत्युक्ते श्रोतुः मनसि आकाङ्क्षा उत्थिता भवति. एवञ्च पाकः इति प्रयोगः क्रियान्तराकाङ्क्षाम् उत्थापयति. तदेव तत्र प्रमाणं. धातूपस्थाप्य क्रियायां तदसम्भवस्य उक्तत्वात्. धातूपस्थाप्य क्रियायां क्रियान्तराय आकाङ्क्षायाः उत्थानं न भवति. अतः खनन्ते खनादिभिः सिद्धत्वेन व्यापारस्य अभिधानं. स्तोकः पाकः इत्यनापस्तेश्च. यदि तत्र खनन्तेन सिद्धावस्थापन्नः व्यापारः न उच्यते तर्हि स्तोकः पाकः इति प्रयोगः न स्यात्.
स्तोकः पाकः इति अपि प्रयोगः अस्ति। स्तोकं पाकः इति यथा प्रयोगः तथैव स्तोकः पाकः इत्यपि प्रयोगः अस्ति। स्तोकं पाकः इति प्रयोगे धात्वर्थ साध्यावस्थापन्ने फले अन्वेः स्तोकशब्दस्य इत्युक्तम्। तद्वत् स्तोकः पाकः इत्यत्र सिद्धावस्थापन्ना क्रिया अस्ति खञ्प्रत्ययस्य अर्थः तस्याम् अन्वेः। अतः यदा खञ्वस्थाप्यस्य व्यापारस्य लिङ्गसङ्ख्याद्यन्वित्वं तद्वत् तद्विशेषणभूतस्तोकशब्दस्यापि लिङ्गसङ्ख्याद्यन्वेः। अदेव स्तोकः पाकः इति भवति। तस्मात् धात्वर्थान्वये स्तोकादिशब्देभ्यो द्वितीया खञर्थान्वये प्रथमा पुल्लिङ्गता चेति सत् तत्सिद्धये खञादेः शक्तिः उपेया। धात्वर्थान्वये धात्वर्थ फलान्वये स्तोकादिशब्देभ्यः द्वितीया भवति। खञर्थ व्यापारान्वये प्रथमा पुल्लिङ्गता च तत्सिद्धये खञादेः शक्तिरुपया। खञादेः प्रत्ययस्य शक्तिः स्वीकर्तव्या अस्ति। खञ्प्रत्ययस्य कुत्र शक्तिः? सिद्धावस्थापन्ने व्यापारे शक्तिः। एवञ्च खञ्प्रत्ययस्य वाच्यः अर्थः सिद्धावस्थापन्नः व्यापारः। तत्र अन्वयात् विशेषणस्य स्तोकशब्दस्य पुंलिङ्गता प्रथमा एकत्वं सर्वम्। एतेन खञादेः प्रयोगसाधुता मात्रमिति नैयायिकनव्योक्तम् अपास्तम्। नैयायिकनव्यादीनां मते खञादेः साधुता प्रयोगसाधुता मात्रं पाकः इति प्रयोगः साधुः इत्येव ते वदन्ति। अत एव खञ्प्रत्ययः भावार्थे विहितः। धातोः अर्थः अस्ति, एवञ्च धातोः अर्थः व्यापारः। सः व्यापारः तत्र व्यापारः तत्र खञ्प्रत्ययान्तेन बुध्यते। एवञ्च तादृशप्रयोगः साधु पाकः इति प्रयोगः साधु न केवलं पचति इति प्रयोगः साधु, पाकः इति प्रयोगः अपि साधु इति बोधनार्थम् एव, साधुत्वबोधनार्थमेव तत्र खञादेः विधानमिति नैयायिकैः उच्यते। न च खञन्दशक्त्युपस्थाप्यान्वये स्तोकः पाकः इति भवति इति वाच्यम्। खञन्तानुपूर्व्याः शक्ततावच्छेदकृत्ये गौरवाद अनुशासनाश्च खञादेव तथा शक्तिस्वीकारात् इति दिक्। तत्र सिद्धावस्थापन्नः व्यापारः कस्य अर्थः? तत्र स्तोकः पाकः इत्यत्र खञन्दशक्त्युपस्थाप्य अन्वये स्तोकः पाकः इति भवति। एवञ्च तत्र खञन्दशक्त्युपस्थाप्य व्यापारान्वये स्तोकः पाकः इति भवति इति कथयितुं शक्यते इति केषाञ्चित् मतं। तत्र खञन्तानुपूर्व्याः शक्ततावच्छेदकत्वे गौरवात् खञन्द अर्थात् खञ्प्रत्यय पर धातोः अर्थः अस्ति। एवञ्च तत्र शक्तिः स्वीक्रियते तर्हि शक्ततावच्छेदकं खञन्तानुपूर्वी धातुः
खञ् प्रत्ययः इति आनुपूर्वी इति स्वीकारे गौरवमस्ति। केवलस्य घञ् प्रत्ययस्य अर्थः सिद्धावस्थापन्नः व्यापारः इति कथनम् उचितं, तत् शक्यञ्च। तस्मिन् अवसरे खनन्तावस्थाप्य खनन्ते तादृश क्रमेण तादृश आनुपूर्व्या एव तादृशव्यापारः अभिधीयते इति कथने गौरवम्। पुनः अनुशासनमपि अस्ति। कथं? भावे इति अनुशासनं। घञ्प्रत्ययस्य भावे इत्यनुशासनम्। एवञ्च अनुशासनाच्च घञादेरेव भावार्थे खञ्प्रत्ययस्यैव आचार्येण पाणिनिना अनुशासनात् तथा शक्तिः स्वीक्रियते। एवञ्च खञ्प्रत्ययस्य व्यापारे शक्तिः स्वीक्रियते। कस्मिन् व्यापारे? सिद्धावस्थापन्ने व्यापारे शक्तिः तत्र स्वीक्रियते। एवञ्च घञ्शक्त्यभिप्रायेण कृदभिहितः इति भाष्यम् अतो न तद्विरोधः इति भावः। कृदभिहितो भावो द्रव्यवत् प्रकाशते इति भाष्यं। भाष्यकारवचनस्य प्रामाण्यं सर्वैरङ्गीक्रियते। एवञ्च खञ् इत्यस्य शक्तिं स्वीकृत्य प्रत्ययस्य तादृशव्यापारे सिद्धावस्थापन्ने व्यापारे शक्तिं स्वीकृत्य भाष्यकारः कृदभिहितो भावो द्रव्यवत् प्रकाशते। द्रव्यवत् प्रकाशते नाम लिङ्गसङ्ख्यान्वित्वेन शोभते। लिङ्गम् अपि अन्वेति कृदभिहिते भावे, संख्या अपि अन्वेति, कारकत्वेन अपि तस्य अन्वयः अस्ति। अतः भाष्यविरोधः नास्ति। एवमेव स्वीकर्तव्यमिति। तिङन्तस्थले यथा स्वीक्रियते तथैव न कृदन्तस्थले भेदः अस्ति इति तादृशभेदः अत्र उपपादितः। पुनः भूषणसारे उच्यते ननु कारकाणां भावनान्वयनियम एव पाक इत्यादवपि कर्मषष्ट्यनुसारेण भावनायाः वाच्यत्वं सिद्ध्यति स एव कुतः इत्याशङ्कां समासत्ते। कारकाणां भावनान्वयनियमः एव एवञ्च पाक इत्यादवपि कर्मषष्ट्यनुसारेण भावनायाः वाच्यत्वं सिद्ध्यति। सः कुतः कस्मादेवम् इति आशङ्का अस्ति। तर्हि अत्र भावनायां यद्यत् अन्वेति तद्विषये अत्र कारिका अवतार्यते। सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमो वतिः धातुसम्बन्धाधिकारनिष्पन्नम् असमस्तनन्य तथा यस्य च भावेन षष्ठी चेत्युतिदं त्वयं साधुत्वम् अष्टकस्य अस्य क्रियैव अवधार्यतां। क्रियया एव अत्र अष्टकस्य साधुत्वं। क्रियान्वये एव अष्टानां केषामष्टानां सम्बोधनान्तं कृत्वोऽर्थाः कारकं वतिप्रत्ययः प्रथमवारमुक्तः वतिप्रत्ययः धातुसम्बन्धे प्रत्ययाः इति अधिकारे निष्पन्नाः शब्दः असमस्तनन्य
समासे विद्यमानः नञ् प्रसज्यप्रतिषेधीयः नञ् तथा यस्य च भावेन भावलक्षणं षष्ठी च इति भावलक्षण सप्तमी तथा भावलक्षण षष्ठी एवञ्च एतेषां सर्वेषामपि साधुत्वं क्रियया एव व्यापारान्वये एव सम्बोधनान्तस्य क्रियायाम् अन्वयः अत्र विशदीकरणं भवति सम्बोधनान्तस्य क्रियायाम् अन्वयः त्वं ब्रूहि देवदत्त इत्यादौ निघादानुरोधात् समानवाक्ये निघादयुष्मदस्मदादेशाः इत्यनेन समानवाक्ये एव तद्विधानात् उक्तं च वाक्यपदीये सम्बोधनपदं यच्च तत्क्रियायां विशेषणं व्रजानि देवदत्तेति निघादोऽत्र तथा सति सम्बोधनान्तम् इदानीं देवदत्त इति सम्बोधनान्तं व्रजानि अहं व्रजानि देवदत्त देवदत्तं सम्बोध्य कश्चित् वदति व्रजानि देवदत्त तद्वत् त्वं ब्रूहि देवदत्त त्वं ब्रूहि देवदत्त तत्र ब्रूहि इति तिङन्तं तदनन्तरं देवदत्त इति सम्बोधनं देवदत्त इत्यस्य कुत्र अन्वयः ब्रूहि इति तिङन्तेन अन्वयः किं कारणम् एवमस्ति चेदेव तिङ् अतिङः तिङन्तात् परम् अतिङन्तं निहन्यते तिङन्तात् परस्य अतिङन्तस्य अनुदात्तः स्वरः भवति एवं देवदत्त इति सम्बोधनपदस्य अनुदात्तत्वसिद्ध्यर्थं क्रियायाम् अन्वयः उच्यते त्वं ब्रूहि देवदत्त एवञ्च समानवाक्ये निघादयुष्मदस्मदादेशाः त्वं ब्रूहि देवदत्त इति एकं वाक्यमिति समानं वाक्यमिति भवति तर्हि समानवाक्ये तिङन्तात् परम् अतिङन्तं निहन्यते त्वं ब्रूहि इत्यस्मात् परं देवदत्त इति सम्बोधनपदम् आगच्छति तस्य सम्बोधनपदस्य ब्रूहि इत्यत्र अन्वयः इति कृत्वा त्वं ब्रूहि देवदत्त इति एकं वाक्यं तत्र विद्यमानस्य सम्बोधनपदस्य अनुदात्तस्वरः सिद्ध्यति प्रश्नसारं पश्यन्तु सम्बोधनान्तस्य क्रियायाम् अन्वयः त्वं ब्रूहि देवदत्त इत्यादौ निघादानुरोधात् समानवाक्ये निघात युष्मदस्मदादेशाः इत्यनेन समानवाक्ये एव तद्विधानात् उक्तं च वाक्यपदीये सम्बोधनपदं यच्च तत्क्रियायां विशेषणं व्रजानि देवदत्तेति निघातोऽत्र सता सति निघातः अनुदात्तः वाक्यपदीयस्य अर्थः स्पष्टः यद् सम्बोधनपदम् अस्ति तदपि क्रियायां विशेषणं क्रियायाः विशेषणं भवति व्रजानि देवदत्तेति निघातः अत्र साहसि व्रजानि अहं व्रजानि अहमिति गम्यते तत्र व्रजानि देवदत्त देवदत्त इति
एकस्मिन् वाक्ये एव वरदानि देवदत्त इति एकं वाक्यम् एवञ्च देवदत्त इत्यस्य कुत्र अन्वयः वरदानि इत्यत्र अन्वयः एवं स्वीकृत्य एकवाक्यत्वम् अस्ति इति कारणेन वरदानि इति तिङन्तात् परस्य देवदत्त इति सम्बोधनस्य अनुदात्तस्वरः सिद्ध्यति। पचति भवति देवदत्त इत्यादौ तु सूत्रभाष्यरीत्या एकवाक्यता सत्वात् स्यादेव निघातः। पचति भवति देवदत्तः पचति भवति देवदत्तः इति पचति इति एकं तिङन्तं भवति इति एकं तिङन्तं तत्र एकवाक्यता अस्ति वा पचति भवति देवदत्तः इत्यत्र एकवाक्यता अस्ति वा तिङ अतिङः अतिङन्तात् परं तिङन्तम् अतिङन्तात् परस्य तिङन्तस्य अनुदात्तः इत्यर्थे तिङतिङः इति सूत्रेता सूत्रकारेण तिङतिङः इति सूत्रकारेण पाणिनिना तिङन्तानामपि एकता स्वीक्रियते। एकतिङ् वाक्यमिति वदां वार्तिककाराणां मते परन्न। एकतिङ् वाक्यम् इति वार्तिककारः एकं तिङन्तम् एकः तिङ् इत्युक्ते प्रत्ययग्रहणे तदन्ताग्राह्यः इत्यतः तिङन्तम् एवञ्च एकं तिङन्तं यस्मिन् तद् एकतिङ् वाक्यमिति वार्तिककारस्य वार्तिकमस्ति। एवञ्च तस्य मते एकस्मिन् वाक्ये तिङन्तद्वयं न सम्भवति। कथं तत्र पचति भवति इत्यत्र एकवाक्यता पचति भवति देवदत्त इत्यत्र एकवाक्यता आगच्छति। भाष्यकारमते पश्यमृगोधावति इत्यस्य एकवाक्यत्वं वदतः भाष्यकारस्य मते एकमेव तिङन्तं वाक्ये अस्तु इति न। तत्र एकस्य तिङन्तस्य मुख्यविशेषत्वम् एकस्य तिङन्तस्य अवयवभूतस्य धातोः अर्थस्य मुख्यविशेषत्वं सम्भवति इत्येव अर्थः। पुनः मतभेदः अस्ति वा भाष्यकारस्य वार्तिककारस्य च इति सन्देहः। तत्र एकतिङ् वाक्यम् इत्यस्य कः अर्थः? एकतिङ् विशेष्यकं वाक्यम् इति तदभिप्रायस्य हेलाराजीये वैयाकरणभूषणे अस्माभिश्च प्रतिपादितत्वात् तन्मतेऽपि भवत्येव इत्यवधेयं। तन्मतेऽपि वार्तिककारमतेऽपि एकवाक्यत्वमस्ति। तस्मात् एकतिङ् वाक्यमित्यस्य एकतिङ् विशेष्यकम् एकः तिङ् एकं तिङन्तं विशेष्यं यस्मिन् तद् वाक्यम् इत्येव अभिप्रायः इति हेलाराजीये हेलाराजकृतवाक्यपदीयव्याख्याने अस्ति। वैयाकरणभूषणे अस्माभिः कौण्डभट्टैरपि प्रतिपादितम्। एवञ्च सूत्रकारस्य मतमेव वार्तिककारस्यापि अस्ति भाष्यकारस्यापि एवमस्ति इति। पुनः कृत्वोर्थाः कृत्वसुच् इति प्रत्ययः संख्यायाः आवर्तिगणने कृत्वसुच्च
पञ्चकृत्वः दशकृत्वः इत्यादि पञ्चवारं दशवारम् इत्यस्ति। एवञ्च कृत्वोत्थाः संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच्च इति क्रियायोगे तत्साधुत्वम् उक्तं। तत्साधुत्वोक्तेः क्रियायाः अभ्यावृत्तिः नाम पुनः पुनः जन्म तस्मिन् द्योत्ये इति तदर्थात्। एवञ्च क्रियायाः पुनः पुनः जन्म द्योत्यते तर्हि एव कृत्वोर्थाः प्रत्ययाः भवन्ति। कृत्वसुच्च सुच्च द्विः त्रिः पञ्चकृत्वः इति कृत्वसुच् प्रत्ययः, द्विः त्रिः इति सुच्च। एवं तादृशप्रत्ययानां क्रियायामेव अन्वयः। किं कारणं? क्रियायाः आवर्तिविषये एव आवर्तिगणने एव ते प्रत्ययाः भवन्ति इति। पुनः कारकम् अपि क्रियायामेव अन्वयति। क्रियान्वये एव कारकाणामपि साधुत्वं। किं कारणं? कारके इत्यधिकृत्य तेषां व्युत्पादनात् विधानं कारकाणां कुत्र अस्ति? कारके इत्यधिकारे। कारकशब्दो हि क्रियापरः करोति कर्तृकर्मादि व्यपदेशानिति व्युत्पत्तेः। कारकम् इत्यस्य व्युत्पत्तिः कथं? करोति इति कारकं। किं करोति? कर्तृकर्मादि व्यपदेशान् करोति। विशिष्ट अपदेशान् संज्ञाः एवञ्च कर्तृसंज्ञा कर्मसंज्ञा करणसंज्ञा इत्यादि करोति क्रिया। एवञ्च कारकं नाम अत्र क्रिया। एवञ्च कारके क्रियायाम् अन्वये अपादानादीनां कारकत्वसंज्ञा। एवञ्च तत्र येषाम् अपादानादिसंज्ञा इष्यते तेषां सर्वेषामपि क्रियायाम् अन्वये एव तादृशकारकत्वम्। तथा च अग्रिमेषु अपादानादिसंज्ञाविधिषु क्रियार्थकारकशब्दानुवृत्त्या क्रियान्वयिनामेव संज्ञे भाष्ये स्पष्टम्। कारके इत्युक्त्वा अग्रिमेषु सूत्रेषु अपादानादिविधिषु अपादानादिसंज्ञाविधायकेषु सूत्रेषु क्रियार्थककारकशब्दानुवृत्त्या क्रियान्वयिनामेव संज्ञा। क्रियायाम् अन्वयिनामेव कारकसंज्ञा अपादानादि कारकसंज्ञा इति भाष्ये स्पष्टम्।